ओम आसुः सिदानो बृकभो न भीमो घना घना चोबलचरिखरीनाम संक्रन्दनो निमिकहि कबीरः शतगुंसेन अजयसा कमिन्द्रः संक्रन्दनेन निमिखेण जिष्णुनाजुतकारेण दुष्यवने न दुष्णुनाथेन्द्रेण अर्जय तत्स्वादं जजुधो नरैखुहस्तेन विगड़ा स इखुहस्तैः स निखङ्गिर्वसी सगुं षष्ठा सयुध इन्द्रो गणेन सगुं सृजि सोमपावाहो सदिगृधन्वा प्रतिहिता वीरस्ता बृहस्पति परिदीयारथेन रक्षोहान्मितरान् अपबाधमानः प्रभञ्जन् सेनाः प्रमिडो युधा जयन्न समागमेद्यपिता रथानां मा बलविज्ञाय सवीरः प्रवीरः सास्वन्नाजी सहमान उग्रः अभिवीरो अभिशतवासहो जाजैत्रमिन्द्र रथमातिष्ठ गोविदा गोत्रविदं गोविदं वज्रबाहु जयन्तमज्म प्रमिडन्तमोजसा इमगुं सजाता अनुवीर यद्वमिन्द्र गुं सखायो अनुदगुं रबद्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः सतमन्युरिन्द्रः दुष्यवनः पृतनाखाडयुधियोस्माक गुंसेन अवतु प्रयसो इन्द्राशान्नेता बृहस्पतिर्दक्षिण जनः पुर एतु सोमः देवसेनानामभिभञ्जतेन जयन्तेनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं सर्दग्रह्मा महामनसा भुवनशवानां घो घो देवानां जयतामुदसाद उर्धरिकेमघवन्नायुधान्य तद्वनां मामकानां मनागुं सेयुद्भद्रहन्नुवा जिनाम्बा जिनान्युद्रधारा जयता जन्तु घोगाः अस्माकमिन्द्रः द्रमिते कतवजे कतमाकं ज इकवस्ता जयन्त अस्माकं वीरा उत्तरे भवन्तस्मा उदेवा अवदाहवेगो अमीखाञ्चितं प्रतिलोभयन्ते गृहाणा गन्वपि परे अभिप्रेः निर्धररसोकैरन्धैनां सजन्ताम्ब अवदृष्टा परापदसरभ्ये ब्रह्मसगुंसिते कक्षान्मित्रान् प्रपद सुमामी काञ्चनक्षिका प्रेता जयतानन्द्रो वः तरमेक्षतुग्रावः सन्तुवावो नादृग्या यथा सदा असौ जातेनामरुदः परे कामव्यतिनोजसात् प्रथमाना तांगो हततमसापवृतेन यथामि अन्यो अन्नन्न जानान यत्र बाणाः सम्पदन्ति कुमारा विजिका इव तन्न इन्द्रो बृहस्पति निरादितिः धर्मयक्षतो विधवाः धर्मयक्षतो मर्माणिति बर्मणाच्छादयामि सोमस्वा राजा मृतेनानुपसाम्मा औरोर्वर्यो वरुणसे क्रीडोतु जयन्तन्त्वा